ॐ एता उत्या उषसः केतुमक्रतपूर्वे अर्धे रजसो भानुमञ्जते निष्कृण्वादा आयुधानि वधृष्णवः प्रतिगावो रोषीर्यन्ति मातराः उदपप्तन्नरुणाभानवो वृथा स्वायुजो अरुषीर्गा आयुक्षत अक्रन्नुशासो वयुनानि पूर्वथा रुषन्तं भानुमरुषीरसिश्रयुः अर्चन्ति नारीरपसोडभिष्टिभिः समानेन योजनेनापरावताः इषं वहन्ति सुकृते सुदानवे विश्वे दह यजमानाय शुण्वते अधिपेशां शिवपते नृतुरिवापोर्णुते वक्ष उस्रे बबर्जहम् ज्योतिर्विश्वस्मै भुवनाय कृण्वति गावो नौ व्रजं यो उषा आवर्तमः प्रत्यर्चीरुषदस्या अदर्शि वितिष्ठते बाधते कृष्णमभ्वम् स्वरुर्नपेशो विदथेष्वञ्जन् चित्रं दिपो दुहिता भानुमश्रेत् अतारिष्मतमसस्पारमस्योषा उच्छन्ति वयुना कृणोति श्रिये छन्दो न स्मयते विभाति सुप्रतीकासौ मनसा याजिगः भास्वति नेत्रे सुनृतानां दिवस्तवे दुहिता गोतमेभिः प्रजापतो ध्रुवतो अश्वबुद्ध्यानुशोको अग्राम् उपमासि बाजान् उषस्तमश्यां यशसं सुवीरं दासप्रवर्गं रयिमश्वबुद्ध्यं सुतं साश्रवसाया विभासि बाजप्रसूता सुभगे बृहन्तम् विश्वादिदेवी भुवनाभिचक्ष्या प्रतीचि चक्षुरुर्विया विभाति विश्वं जीवं चरसे बोधयन्ति विश्वस्य वाचमभिदन्मनायोः पुनः पुनर्जायमाना पुराणी समानं वर्णमभिशुम्भमाना श्वघ्नीव कृत्नुर्विज आमिनानामर्तस्य देवी जनयन्त्यायोः व्योर्न्वति दिवो अन्ताम् अबोध्यपस्वसारं सनुतर्यो योति प्रमिनति मनुष्या युगा नियोषा जारस्य चक्षसा विभाति पशून्न चित्रा सुभगा प्रथाना सिन्धुर्नक्षोदपुर्विया व्यश्वैत् अमीनति दैव्या निव्रतानि सूर्यस्य चेति रश्मिभिर्दृशाना उषस्तच्चित्रमाभरास्मभ्यं वाजिनीवति येन तोकञ्चतनयं च धामहे उषो अद्येह गो मत्यश्वावति विभावरी रेवदस्मेऽभ्युच्छसूनृतावति युक्ष्वा हि वाजिनी भत्यश्वाम् अत्यारुणाम् ओषः अथा नो विश्वासौ भगान्यावः अश्विना भर्तिरस्मदा गोमद्दस्राहिरन्यवत् अर्वाग्रथं समनसा नियच्छतम् या वित्था श्लोकपादिवो ज्योतिर्जनाय चक्रथुः आन ऊर्जं वहतमश्विना युवम् एह देववायो भुवा दस्राहिरन्यवर्तनी उषर्बुधो वहन्तु सोमपीतये हरिः ओ